Done, Mataji. I'll take leave. Hare Krishna, Mataji. Yes, Prabhuji. Hare Krishna. Thank you. नैवं पापम् अवाप्स्यसि नीहाभिक्रमनाशोऽस्ति कार्पण्यदोषोपहता स्वभावा पृच्छामि त्वां धर्मसम्मूढचेता यश्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं चादिमां त्वां प्रपन्नम् श्रीभगवानुवाच अशोच्यान् अन्वशोचस्त्वं प्रज्ञावादांश भाषसे गतासून् अगतासूंश्च नानुशोचन्ति पण्डिता देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरा प्राप्ति धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णा सुखदुःखदा आगमापायिनो नित्यास् सांसितीक्षस्व भारत यं हि न व्यथयन्ति ते पुरुषं पुरुषर्षभा समाधुक्खा सुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सखा उभयोरपि दृष्टान्तस्तनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वं इदं ततं विनाशामव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्ता इमे देहा नित्यास्योक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युध्यस्व भारत न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयात् अजो नित्य शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयात् नवानि देहि
छिन्दन्ति शस्त्राणि नैनं दहति पावका न चैनं क्लेदयन्त्यापो न शोषयति मारुता अथ चैनं नित्यजातं नित्यं मामन्यसे व्रतं तथापि त्वं महाबाहो नैवं शोचितुम् अर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्माद् अपरिहार्येति न त्वं शोचितुम् अर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्या आश्चर्यवच्चैनमन्या शृणोति श्रुत्वापि न वेद न चैव कश्चित् सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धि एकेहा कुरु नन्दन बहुशाखा हि अनन्तश्च बुद्धयो अव्यवसायिन विषया विनिवर्तन्ते निराहारस्य देहिनां रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते ध्यायतो विषयान् पुंसा सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमा स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्ना चेतसो ह्याशु बुद्धिपर्यावतिष्ठते यज्ञार्थात् कर्मण अन्यत्र लोकोऽयं कर्मबन्धना तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर यज्ञशिष्टाशिना सन्तो मुच्यन्ते सर्वकिल्बिषै भुञ्जते त्वघं पापा ये पचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्याद् अन्नसम्भवात् यज्ञाद्भवति पर्जन्यो यज्ञकर्मा समुद्भवात् प्रकृते क्रियमाणानि गुणैकर्माणि सर्वशः अहङ्काराविमूढात्मा कर्ताहमिति मन्यते मयि सर्वाणि कर्माणि सन्न्यास्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरा काम एषा क्रोध एषा रजो गुणा समुद्भवा महाशनो महापाप्मा विद्येनामिह वैरिणम् इमं विवस्वते योगं प्रोक्तवानमव्ययम्
दिवस्मानमहे प्राह मनुरीक्ष्वा कवि ब्रवीत् एवं परम्परा प्राप्तम् इदं राजर्षयो विदुः सकाले नेह महता योगो नष्टा परन्तपा स एवायं मया तेद्य योगः प्रोक्तः पुरातना भक्तोऽसि मे सखा चेति रहस्यं हेत्यदुत्तमम् बहूनि मे व्यतीतानि जन्मानि तव चार्जुन कान्यं वेद सर्वाणि न त्वं वेत्त परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वथा त्यक्त्वा देहं पुनर्जन्म नैति मामेति सार्जुन वीतरागा भयक्रोधा मन्मया मामुपाश्रिता बहवो ज्ञानतपसा भूता मद्भावमागता ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्याकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिता समदर्शिना भोक्तारं यज्ञतपसां सर्वालोकमहेश्वर Hare Krishna, Dandavata Pranams to all the dear devotees. I would request all the reciters to prefix your name with the chapter number so that it will be easy for me to locate you. And please raise your hand. Hare Krishna. Yes. So I welcome all of you on behalf of ISKCON Mangaluru to this sloka recitation program on the auspicious day of this Ekadashi. So we are going to recite the entire 700 shlokas, so which is very auspicious. We are reciting it with the association of devotees. So I would request all of you to please stay muted and follow the reciter. At the end of each chapter, all of us will recite Hare Krishna Mahamantra twice and continue to the next chapter. So now let us start with the prayer.
Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Ajnanaatimirandasya Jnananjana Shalakaya Chakshurvunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupaha Kada Mahyam Dadati Swapadantikam Vandeham Shri Guroh Shri Yuta Padakamalam Shri Gurun Vaishnavanscha Shri Rupam Sagrajatam Sahagana Raghunathanvitam Tam Sajivam Sadvaitam Savadhutam Parijana Sahitam Shri Krishna Chaitanya Devam Shri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitamscha Nama Om Vishnu Padaya Krishna Prestaya Bhutale Shrimate Bhakti Vedanta Swamin Iti Namine Namaste Saraswate Deve Gauravani Pracharine Nirvishesha Shunyavadi Paschatya Deshatarine. Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Shri Vasadi Gaura Bhakta Vrinda Vancha Kalpatarubhyascha Kripa Sindhubhya Evacha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha. He Krishna Karuna Sindhu Dinabandhu Jagatpate Gopesha Gopika Kanta Radha Kanta Namostute Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Vrishabhanusute Devi Pranamami Hari Priye Vancha Kalpatarubhyascha Kripa Sindhubhya Evacha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha. Hare Krishna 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 Hare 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 Rama, Rama Rama, Hare Hare. Yes, let us start with the Gita Mahatmya. So, benefits of reading Bhagavad Gita, Gita Mahatmya by Sri Shankaracharya. Gita Shastram idam punyam Yaha pathet prayata puman Vishnuhu padam avapnoti bhaya shokhadivarjitaha. If one properly follows the instructions of Bhagavad Gita, one can be freed from all the miseries and anxieties of life. One will be freed from all fears in this life, and one's next life will be spiritual. गीताध्यायनशीलस्य प्राणायामा परस्य च नैव सन्ति हि पापानि पूर्वजन्मा कृतानि च. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Maline mochanam pumsam jalasnanam dine dine sakrit gitamrita snanam samsara malanashanam. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugita Kartavya Kim Anhe Shastra Vistare Ya Swayam Padmanabhasya Mukha Padmadvini Srita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in the mundane activities that
It is not possible for them to read all the Vedic literatures, but this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literatures, and especially because it is spoken by the Supreme Personality of Godhead. भारतामृता सर्वस्वं विष्णुर्वक्त्राद्विनिसृतं गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते. One who drinks the water of the Ganges attains salvation. So what to speak of one who drinks the nectar of Bhagavad Gita? Bhagavad Gita is the essential nectar of the Mahabharata, and it is spoken by Lord Krishna himself. Sarvopanishado gavo dogdha gopala nandanaha partho vatsaha sudhir bhokta dugdham gitamritam maha. This Gitopanishad, Bhagavad Gita, the essence of all the Upanishads, is just like a cow, and Lord Krishna, who is famous as a cowherd boy, is milking this cow. Arjuna is just like a calf, and learned scholars and pure devotees are to drink the nectarian milk of Bhagavad Gita. Ekam shastram devaki putra geetam, eko devo devaki putra eva, eko mantrastasya namani yani, karmapyekam tasya devasya seva. Let there be one scripture only, one common scripture for the whole world, Bhagavad Gita. Let there be one God for the whole world, Sri Krishna. Let there be only one hymn, one mantra, one prayer, the chanting of his name. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Let there be one work only, the service of the Supreme Personality of Godhead. Hare Krishna. Yes, Hare Krishna, Supreme Mataji. You can start sharing the screen from chapter 1. Hare Krishna, Tyagaraj Prabhuji, please unmute. Hare Krishna Mataji. Yes, Prabhuji. You can start, Prabhuji. Okay. Atha pratamodhyayaha Arjuna Vishada Yogaha Dhritarashtra Huvacha Dharma Kshetre Kurukshetre Samaveta Yuyutsavaha Mamakaha Pandavaschaiva Kimakurvata Sanjaya Sanjaya Huvacha Društva tu Pandavanikam Yudam Duryodhanastada Acharyamupasangamya Raja Vachanamabravit Pashvaitam Panduputranam Acharya Mahatim Chamom Yudam Drupada Putrena Tava Sishyena Dhimata Atra Sura Maheshvasaha Bhimarjuna Samayudhi Yuyudhano Viratascha Drupadascha Maharataha Drushtaketus Chekitanaha Kasirajascha Viryavan Purujit Kunti Bojascha Saibhascha Narapungavaha Yudhamanyuscha Vikrantaha Uttamojascha Viryavan Saubhadro Drupadeyascha Sarva eva Maharataha Ashmakam tu Visishtaye Tanni Bodhadvijotama Nayaka Mama Shainyasya Shangnartam Tan Brahmimite Bhavan Bhishmascha Karnascha Krupascha Samitinjayaha Asvattama Vikarnascha Somadattistataiva cha Anne cha Bahavam Suraha Madarte Tekta Jivitaha Nana Sastra Praharanaha Sarve Yuddha Visharadaha Aparyaptam Tadasmakam Balam Bhishma Birakshitam Paryaptam Vidam Netesham Balam Bhima Birakshitam
आयनेषु च सर्वेषु यथा भागामवस्थितः भीष्मामेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जयनर्षं कुरुरुद्धः पितामहः सिंहनादं विनोद्योचै शङ्खं दद्मो प्रतापवान् ततः संख्यश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् ततः श्वेतैर्हययुक्ते महति सैन्दन्यस्थितौ माधवः पाण्डवश्चैव दिव्यो शङ्को प्रदत्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्कं भीमकर्मावृकोदरः अनन्तं विजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषो मणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकीश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्कान्दुद्मः पृथक् पृथक् सघोषादार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो विनुनादयन् अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदामाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युता यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमाननवेक्षेऽहं यतेऽत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रिया चिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणा प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समावेतान् कुरुनिति तत्र पश्यत् स्थितान् पार्थः पिता नता पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् संकीस्तदा सस्वरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धून् वावस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सिदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते अस्तात् वक्चैव परिदह्यते न च संज्ञोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषमर्थे काक्षितं नो राज्यं भोगा सुखानि च तयिमेव स्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्यः पितरः पुत्रः
तथैवाचा पितामहा मातुलः श्वशुरः पौत्रः शाल्यः सम्बन्धिनस्तदा एतानहन्तुमिच्छामि ज्ञातोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य एतो हा किं नु महि कृते निहत्येदार्तराष्ट्रानः कप्रीति स्याज्जनार्दन पापमेवाश्रयेदेऽस्मान् अत्वैतानातितायिनः तस्मान्नर्हं वयं हन्तुं दार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधवाम् यद्यपेते न पश्यन्ति लोभोपहता चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकम् कथं नाज्ञेयमस्माभिः पापादस्मानिवर्तितुं कुलक्षय कृतं दोषं प्रपाश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलाधर्मः सनातनः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवात्युत अधर्माभिभवात् कृष्ण प्रद्युष्यन्ति कुलस्त्रियः स्त्रीषु दुष्ट्वासु वाष्णेय जायते वर्णशङ्करः शङ्करो नरकायेव कुलज्ञानं कुलस्य च वदन्ति पितरो ह्येषां लुप्तपिण्डोदकाक्रियः दोषैरैतेह कुलज्ञानं वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्मः कुलाधर्मश्च शाश्वतः उत्सन्ना कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यानुशुश्रुमा अहो बता महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यतः यदि माम प्रतीकारम् असस्त्रं शस्त्रपाणयः दार्तराष्ट्ररणे अन्यु तन्मे क्षेमातरं भवेत् संजय उवाच एवमुक्त्वार्जुनः शङ्के रथोपस्थ उपाविशत् विसृज्य ससरं चापं शोकसंविघ्नमानसः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। हरे हरे कृष्णा कृष्णा हरे हरे राम हरे राम राम हरे राम हरे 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 राम हरे हरे राम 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 हरे राम हरे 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 राम हरे राम राम हरे हरे ಎಸ್ ಶೋಭಾ ಅವರೇ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ. ಹರೇ ಕೃಷ್ಣ. Hare Krishna Mataji. ಹರೇ ಕೃಷ್ಣ. Hare Krishna to everyone. Atha dvitiyodhyayaha Sankhya Yoga Sanjaya Uvacha Tam tata krupaya vishtam Ashrupurna kulekshanam Vishidantam idam vakyam Uvacha Madhusudana. Shri Bhagavan Uvacha Kutasva Kashmalam idam Vishame samupastitam anaryajushtamasvargyam akirti karamarjuna klaibyam masmagamak partha naitatvayupapadyate kshudram hrudaya daurbalyam tyaktotishta parantapa. Arjuna uvacha katam bhishmamaham sanke dronancha madhusudana ishubhi pratiyotsami pujarha varisudana. Guru nahatva hi mahanubhavan shreyo bhoktum
वैक्ष्यामपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरियो यद्वा जयेमा यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्ते अवस्थिता प्रमुखे दार्ता राष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्म सम्मूढा चेताः श्रेयस्यानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम् न हि प्रपश्यामि मम पनुद्यात् यज्जोकमुच्चोषणम् इन्द्रियाणाम् अवाप्य भूमावसपत्नमृतं राज्यं सुराणम् अपि चाधिपत्यम् संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः न योत्स्या इति गोविन्दा उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः श्रीभगवानुवाच अशोच्य अन्वशोचस्त्वं प्रज्ञावादांश भाषसे गतासून् अगतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरा प्राप्ति धीरस्तत्र न मुह्यते मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदा आगमापायिनो नित्या तान्तिपेक्षस्व भारत यं हीना व्यतयन्त्येते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्ता अनयो तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्ता इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युध्यस्व भारत एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भाविता वा न भूयाः अजो नित्या शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनं मजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नावानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेद्यन्तापो न शोषयति मारुतः अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्यो शोष्य एव च
नित्यः सर्वगतस्ताणोर् अचलोऽयं सनातनः अव्यक्त्योऽयम् अचिन्योऽयम् अविकार्योऽयमुच्यते तस्माद्देवं विदित्वैनं नानुशोचितुमर्हसि अत चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्मामृतस्य तस्मात् अपरिहार्तेन न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तानिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चित् एनम् आश्चर्यवत् वदति तथैव चान्याः आश्चर्यवच्चैन्यमन्ये शृणोति श्रुत्वापीनं वेद न चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्षा न विकम्पितुमर्हसि धर्म्याद्युद्धश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छाया चोपपन्नं स्वर्गद्वारामपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ चैत्वम् इमं धर्म्यं संग्राम्यं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययाम् सम्भावितस्य च कीर्तिं मरणादतिरिच्यते भयाद्रणदुपरतां मंस्यन्ते त्वां महारथाः एषा च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादान् च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चया सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्वं नैवं पापम् अवाप्स्यसि एषा ते विहिता सांख्ये बुद्धियोर्गे त्रिमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धि एकेहा कुरु नन्दन बहुशाखा हि अनन्तश्च बुद्धयो अव्यवसायिनाम् यामिमां पुष्पितां वाचां प्रवदन्ना विपश्चितः वेदावादारथा पार्थ नान्यादस्तीति वादिनः कामात्मनः स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेषा बहुलां भोगैश्वर्या गतिं प्रति भोगैश्वर्या प्रसक्तानां तया प्रहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्या विषया वेदा निस्त्रैगुण्यो भवार्जुना निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान्
यावनार्ता उदापाने सर्वर्था सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्याभिजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भोर्मा ते सङ्गोऽस्त्वकर्मणि योगस्था कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्या सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्विच्छ कृपणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्न नामयम् यदा ते मोहाकलिलं बुद्धि व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिवि प्रतिपन्ना ते यदा स्थास्यसि निश्चला समाधाव अचला बुद्धि तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितिदिः किं प्रभाषेत किमासीता व्रजेत किम् श्रीभगवान् उवाच प्रजाहाति यदा कामान् सर्वान् पार्था मनोगतान् आत्मनेवात्मना तुष्टः स्थिता प्रज्ञस्य दोच्यते दुःखेषु अनुद्विग्नमनः सुखेषु विगतस्पृहः वीतरागा भयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्र नभिस्नेहः तत्र प्राप्याशुभाशुभम् नाभिनन्दन्ति न द्वेष्टि तस्या प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणेन्द्रियार्थेभ्यः तस्या प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमातीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्ता असीत मत्परः वशे हि यस्य इन्द्रियाणि तस्या प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसा संगास्तेषुपजायते संगात् संजायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमा स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषा विमुक्तैस्तु विषयान् इन्द्रियैश्चरन् आत्मवश्यै विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायसे प्रसन्नचेतसो ह्याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य नाचायुक्तस्य भावना नाचाभावयतः शान्तिर् अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनो नो विधेयते तदस्य हरति प्रज्ञां वायुर्नामा इवाम्बसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्या प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां
तस्यां जागति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणाम् अचला प्रतिष्ठां समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे सा शान्तिमाप्नोति न कामकामी विहाय कामान् या सर्वान् पुमां चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति एषा ब्राह्मी स्थितिः पार्था नैनां प्राप्य विमुह्यति स्थित्वस्यान्तकालेऽपि ब्रह्मा निर्वाणमृच्छति ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्णा कृष्ण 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 हरे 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 राम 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 हरे कृष्ण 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 हरे हरे राम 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 हरे हरे हरे। यतीश पोरवाल, प्लीज अनम्यूट। हरे कृष्ण एवरीवन। अथ तृतीयो अध्यायः कर्मयोग। अर्जुन उवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामीषेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। न कर्मणामनारम्भा नैष्कर्म्यं परुषोश्रुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु निश्चत् कर्मकृत् कार्यते हावश कर्म सर्वप्रकृतिजैर्गुणे। कर्म इन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस उच्यते। यस्ते इन्द्रियाणि मनसा नियम्यार्भतेऽर्जुन कर्मेन्द्रिय कर्मयोगम असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्मजायो अकर्मण शरीरयात्रापि च ते न प्रसेदयेद कर्मण। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धन तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञ प्रजा श्रेष्ठा पुरोवाच प्रजापति अनेन प्रसविष्यध्वम् एषवोस्त्विष्ट कामधो देवान् भावयतानेन ते देवा भावयन्तु वा परस्परं भावयन्त श्रेय परमवाप्स्यथ। इष्टान् भोगानि वो देवा दास्यन्ते यज् भाविता तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव स। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुज्यते ते त्वघं पापा ये पचन्त्यात्मकारणात्। अन्नाद् भवन्ति भूतानि पर्जन्याद् अन्नसम्भव
यज्जात् भवति पर्जन्यो यज्ञ कर्म समोद्भव कर्म ब्रह्मोद्भवं विद्वि ब्रह्माक्षर समोद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति अय अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानव आत्मन्येव सन्तुष्टस्तस्य कार्यं न वेद्यते नैव तस्य कृतेनार्थो न कृतनेह कश्चन न चास्य सर्वभूतेषु कश्चिद् अर्थव्यपाश्रय तस्माद् असक्त सततं कार्यं कर्म समाचर असक्तो हाचरन् कर्म परमाप्नोति पुरुष कर्मणैव हि संसिद्धिम् आस्थिता जनकादय लोकसङ्ग्रमेवापि सम्पश्यन् कर्तुमर्हसि यद् यद् आचरति श्रेष्ठस्तत्तद् एवेतरो जन स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थस्ति कर्तव्यं त्रिषु लोकेषु किंचन नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदि एहं न वर्तेयं जातु कर्मण्यतान्द्रित मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वश उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करश्च कर्तास्याम् उपहन्याम् इमा प्रजा सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्त चिकीर्षुर्लोकसङ्ग्रम न बुद्धिभेदं जनयेद अज्ञानां कर्मसङ्गिनां जोष्येत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वश अहंकार विमूढात्मा कर्ताहम् इति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्यात्मतचेतसा निराशीर्निर्ममो भूत्वा युद्धस्व विगतज्वर ये मे मतम् इदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढास्तान् विद्विनष्टान् चेतस सदृश्यं चेष्टते स्वस्या प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ हास्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुण परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भयावह अर्जुन उवाच अथ केन प्रयुक्तोऽयं
पापं चरति पुरुष अनिच्छन् अपि वाष्णेय बलादीव नियोजितः। श्रीभगवानुवाच कामैष क्रोधैष रजोगुणसमुद्भव महाशनो महापाप्मा विद्यन्यम् इह वैरिणम्। धूमेन व्रियते वह्निर्यथादर्शो मलेन च यथोल्बेनावृतो गर्भ तथा तेनेदमावृतम्। आवृत्तं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च। इन्द्रियाणो मनोर्बुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोह अत्येष ज्ञानमावृत्य देहिनम्। तस्मात् त्वम् इन्द्रियाण्यो नियम्य भरतर्षभ पापमानं प्रजह्योनं ज्ञानविज्ञाननाशनम्। इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु स। एवं बुद्धे एव परं बुद्ध्वा संस्थाप्यात्मात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण अर्जुन संवादे कर्म योगो नाम तृतीयो अध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे राम हरे राम राम Yes, Yashaswini, Hare Krishna. Hare Krishna, Yashaswini. Can you please unmute? Am I audible, Mataji? Yes, yes, yes. Okay. Om Shri Krishna Paramatmane Namaha. Shri Bhagavanuvacha Imam Vivasvate Yogam Proktavanahamavyayam Vivasvan Manave Praha Manurikshvakave Bravit Evam Parampara Praptam Imam Rajashayo Vidu Sakale Neha Mahata Yoga Nashta Parantapaha साएवयं मया तेज्ञा योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयं त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्ता परन्तप। अजोऽपि सन् अव्ययात्मा भूतनामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभया क्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूतमद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्ता इह देवताः क्षिप्रं हि
मानुषे लोके सिद्धिर्भवति कर्म च चातुर्वर्ण्यं मया सृष्टं गुणकर्मा विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मे फले स्पृहा इति मां यो विजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम् किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोधव्यं बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्या कर्म यः पश्यत् कर्मणि च कर्म यः सा बुद्धिमान् मनुष्येषु सा युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयाः कर्मण्याभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराश्रियत चित्तात्मा त्यक्तसर्वापरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धवासिद्धौ च कृत्वोऽपि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानवस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महवि ब्रह्मज्ञो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मा समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मज्ञावापरे यज्ञं यज्ञेनैवोपजुह्यति श्रोत्रादीनीन्द्रियाण्यग्नै संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगज्ञौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञ योगयज्ञस्तथा परे स्वाद्वा यज्ञानयज्ञश्च यतयाः संशितव्रतः अपाने जुह्वति प्राणं प्राणपानं तथा परे प्राणपानगतिरुद्ध्वा प्राणायामापरायणः अपरे नियताहार प्राणन् प्राणेषु जुह्वति सर्वेऽपि यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृता भोजो यान्ति ब्रह्मा सनातनम् नायं लोकस्त्वयज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् वित्ति तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यं यत् यज्ञात् ज्ञानयज्ञा परन्तपा सर्वं कर्म किलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषाणि द्रक्ष्यस्यात्मनतो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजीनं सन्तरिष्यसि यतैदांसि समिद्धोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परं शान्तिम् अचिरेणाधिगच्छति अग्नश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः
योगसन्न्यस्तकर्माणं ज्ञानसङ्गं न संशयम् आत्मवन्तं न कर्माणि निबधन्ति धनञ्जय तस्मज्ञानसम्भूतं हृत्सं ज्ञानासिनातनः चित्वैनं संशयं योगम् अतिष्ठोत्तिष्ठ भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यास योगो नाम चतुर्थोऽध्यायः। हरे कृष्णा हरे कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण राम हरे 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 राम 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 हरे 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 राम हरे राम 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 हरे कृष्ण कृष्ण हरे। Yes, Rama Mani Mataji, please unmute. हरे कृष्ण माताजी। Hare Krishna. ओम अथ श्रीमद्भगवद्गीता अथ पंचमोऽध्यायः कर्म संन्यासयोगः। संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। संन्यासः कर्मयोगश्च निःश्रेयसकारावुभौ तयोस्तु कर्म संन्यासा कर्मयोगो विशिष्यते। श्रेष्ठः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगपृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। यत्साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्नोमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मजितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् शशन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा। कायेन मनसा बुद्ध्या केवल्यैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्तात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकम्। आयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यास्यास्ते सुखं वशी। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कृत्वं न कर्माणि लोकस्य सृजति प्रभु। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं
अमृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्माना स्तन्निष्ठास्तत्परायणं गच्छन्त्यः पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पण्डिताः समदर्शिनः इहैवात्यर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोग दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं संयुक्तः स सुखी नरः योऽन्तः सुकोऽन्तरारामा सत्तान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैवायतात्मानः सर्वभूतहिते रतः कामक्रोधविमुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्या अंशुषैवान्तरे भ्रुवोः प्राणापानौ समो कृत्वा नासाभ्यनन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्निर्मोक्षपारायणः विगेता च भयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे कृष्ण हरे कृष्णा हरे कृष्ण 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 हरे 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 राम हरे राम राम हरे राम हरे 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 कृष्णा कृष्ण कृष्ण हरे कृष्ण हरे राम हरे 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 yes Prasanna please unmute Prasanna Mataji. हरे कृष्ण माताजी। हरे कृष्ण। ओम श्री परमात्मने नमः। अतः षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निर्विघ्नः चाक्रियः।
यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न हस्यन्यसक्तसङ्कल्पः योगी भवति कश्चन आरुरुक्ष्मोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रार्युदासीना मध्यस्तद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यत चित्तात्मा निराशीरा परिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिचीतं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यत चित्तेन्द्रियः क्रियः उपविश्वासने युञ्ज्यात् योगमात्मा विशुद्धये समं काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनसंयम्य मच्चित्तः युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्तः नेङ्गते सोपमा स्मृता योगिनो यत चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धै योगसेवया यत्र चैवात्मनात्मानं शश्यन्नात्मनि तुष्यति सुखमान्त्यतिकः यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितः चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःख संयोग वियैगां योग संहितं स निश्चयेन योक्तव्यः योगो निर्विण्ण चेतसा संकल्प प्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्तवो नियम्यैतत् आत्मन्येव वशं नयेत् प्रशांत मनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तिरजसं ब्रह्मभूतमकल्मषं
युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूत समात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिरं चञ्चलं हि मनः कृष्ण प्रमाधी बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्री भगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असयतात्माना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतः योगाचलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रविम नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपतिः एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेत्तानह्युपपद्यते श्री भगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमताङ्गेः योगभ्रष्टोऽभिजायते अथवा योगिनामेन कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यावशोऽपि जिज्ञासुरपि योगस्य शब्दब्रह्मति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिक कर्मिभ्याशाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मतः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण हरे कृष्ण हरे राम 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 हरे हरे। यस अमृता माता जी प्लीज अनम्यूट। हरे कृष्ण माता जी। हरे कृष्ण। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अधा सप्तमोऽध्यायः विज्ञानयोगः। श्री भगवान् उवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यदा ज्ञास्यसि तच्छृणु।
ज्ञानं तेहं सविज्ञानं मिदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यामवशिष्यते मनुष्याणां सहस्रेषु कच्चिज्जातति सिद्धये यततामपि सिद्धानां कच्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टदा अपरेयामि तस्यन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभव प्रलयस्थदा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययो प्रणवः सर्ववेदेषु शब्दके पौरुषं ऋषु पुण्यो गन्ध पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्वेजस्विनामहं बलं बलवतां चाहं कामरागाविवर्जितं धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभा ये चैव सात्विका भावः राजसास्तामसाच्चये मत्त एवेति तान् विद्धि नत्वाहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेवाय प्रपद्यन्ते मयाज्ञेतां तरन्ति ते न मां दृष्टुतिनो मूढाः प्रपद्यन्ते नराधमाः मायया प्रहृता ज्ञानः आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरार्तार्थी ज्ञानी च भरतर्षभा तेषां ज्ञानि नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थं महांस च मम प्रियः उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवामत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति न महात्मा सुदुर्लभः कामैस्तैस्तैहृतज्ञानः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्ताय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विददाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च तथा कामान् मयैवाविहितान् विहितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तः मया व्ययमनुत्तमं नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययं वेदाहां समतीतानि वर्तमानानि चार्जुन
भविष्यानि च भूतानि मां तु वेद न कच्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां स्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्तः भजन्ते मां दृढव्रतः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्मा तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। हरिः ओं तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विज्ञानयोगो नाम सप्तमोऽध्यायः। हरे कृष्णा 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 हरे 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 राम हरे राम हरे राम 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 हरे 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 कृष्ण हरे राम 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 हरे हरे कृष्णा कृष्णा हरे हरे राम राम। Yes, Krishnan PP, please unmute. हरे कृष्ण। Hare Krishna. ओम श्री परमात्मने नमः। अथ अष्टमोऽध्यायः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गः कर्म संज्ञितः अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च माम् एव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्। कविं पुराणम् अनुशासितारम् अनोरणीयां समनुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं विचरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूढ्याधायात्मनः प्राणम् आस्थितो योगधारणा ओमित्येकाक्षरं ब्रह्म व्याहरन् माम् अनुस्मरन् यः प्रयाति तजन् देहं
स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते होरात्रविदो जनाः अव्यक्ताद्व्यक्तसर्वाः प्रभवन्त्यहरागमे रात्र्यागमे परलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्द्यया यस्यान्तस्थानि भूतानि येन सर्वम् इदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतऋषभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतिह्येते जगतः शाश्वते मते एकया त्वा यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। हरे कृष्ण हरे कृष्णा कृष्ण कृष्ण हरे हरे राम हरे राम कृष्ण हरे कृष्ण कृष्ण हरे राम हरे राम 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 हरे कृष्ण हरे Harshali Gowda, please unmute. हरे कृष्ण। अथ नवमोऽध्यायः राजयोगः। इदं तु ते गुह्यतमं प्रवक्ष्याम्यनुसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धाना पुरुषाः
धर्मास्यस्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वर्यं भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधाय भूतानि कौन्ते प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नं वशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानान्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूता महेश्वरम् मोघाशामोघकर्माणो मोघज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रुताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं कर्तुरहं यज्ञः स्वधाहम् अहमौषधम् अहं मन्त्रोऽहम् अहमेवाज्यम् अहम् अग्निरहं हतुम् पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कारं ऋक्साम यजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयः स्थानं निधानं बीजमव्ययम् तपाम्यहं वर्षं निगृह्णाम्यहम् अहम् उत्सृजामि च अमृतिं चैव मृत्युश्च सदा सज्जहमार्जुन त्रैविद्या मां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना कथं कामकामा लभन्ते अनन्ययाश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेन तश्चैवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि तदासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपश्यसि समूहं सर्वभूतेषु न मे द्वेष्यस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्य सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा
शश्वच्छन्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति मामि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यस्तथा शूद्रा तेऽपि यान्ति परां गतिम् किं पुनर्ब्रह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। हरि ओम्। हरे कृष्ण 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 हरे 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 राम राम हरे हरे राम राम हरे राम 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 हरे हरे कृष्ण कृष्ण Yes, Jyoti Shivadas, please unmute. ओम श्री कृष्ण परमात्मने नमः। अथ दशमोऽध्यायः विभूति योग। श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुषुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजामनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानसम्मोह क्षमा सत्यं दमा शमा सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा समता तुष्टि तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विदा महर्षया सप्त पूर्वे चत्वारो मनवस्तदा मद्भावो मानसा जाता येषां लोक इमा प्रजा एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थमहमज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम् आहुस्त्वामृषयः सर्वे देवर्षिर्नारदस्तदा असितो देवलो व्यासा स्वयं चैव प्रविशि मे सर्वमेतदृदं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवा स्वयमेवात्मनात्मानं वेत्ता त्वं पुरुषोत्तम भूतभावन भूतेश देवदेवा जगत्पदे वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् स्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथया तृप्तिर्हि शृण्वतो नास्ति मे अमृतम् श्रीभगवानुवाच हन्ता ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यता कुरु श्रेष्ठा नास्त्यन्तो विस्तरस्य मे अहम् आत्मा गुडाकेश सर्वभूताशयस्थितः अहमादिंश्च मध्यंश्च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि
वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसूनां पावगश्चास्मि मेरुः शिखिर्नामहं पुरोदसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दा सरसामस्मि सागराः महर्षीणां भृगृहं गिरिमामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्था सर्ववृक्षाणां देवर्षीणां च नारदा गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैस्रवसमश्वानां विद्धि मामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पा सर्पाणामस्मि वासुकी अनन्ताश्चास्मि नागानां वरुणो यादसामहं पितॄणामरम्या चास्मि यमः यमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवतामस्मि रामः शस्त्रभृतामहं दशानामगरश्चास्मि स्रोतसामस्मि जानवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादा प्रवददामहम् अक्षराणामगरोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षया कालो दाताहं विश्वतो मुखः मृत्यु सर्वहरश्चाहमुद्भवश्च भविष्यतां कीर्तिः श्रीर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहत्सामा तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽर्हं ऋतूनां कुसुमाकरः युधं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषदां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्छामि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्स्यान्मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तु देशदा प्रोक्तो विभूतेर्विस्तरो मया यद्यत् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश सम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन इष्टभ्याहमिदं कृष्णा मेघांशेन स्थितो जगत् ओम तत्सदिति श्री भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योग नाम दशमोऽध्यायः। हरे राम हरे कृष्ण कृष्ण हरे राम हरे राम हरे राम हरे राम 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 हरे कृष्ण Hare Krishna, Vijayalakshmi. Yes, please unmute. Yes, madam. Om Shri Paramatmane Namaha. अत एकादशोऽध्यायः अर्जुन उवाच मत्तनुग्रहाय परमं गुह्यम् अध्यासंचितं यद्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्यौ हि भूतानां सुहृदौ विस्तरोषयो मया त्वत्कमलपत्राक्ष माहात्म्यम् अभिचाव्ययम् एवं एतत् यदा तत्त्वम् आत्मानं परमेश्वर दृष्टिम् इच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्चक्यं मया द्रष्टुम् इति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्री भगवानुवाच
पश्य मे पार्थ रूपाणि शतशोक सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादिदत्यान् वशुन् रुद्रान् सुविघ्नौ मरुदस्तदा बहुन्यसृष्टपूर्वाणि पश्यास्तर्याणि भारत इहैकस्तं जगत्कृष्णं पश्चास्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुम् इच्छसि न तु मां शक्यसे दृष्टम् अनेनैव चक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमैश्वरम् संजय उवाच एवम् उक्त्वा ततो राजन् महायोगेश्वरो हरि दर्शामास पार्थाय परमं रूपम् ऐश्वरम् अनेकवर्तनयनम् अनेकाद्भुत दर्शनम् दिव्यपरणं दिव्यानेकात्यतायुतं दिव्यमाल्यां परतरं दिव्यगन्धानुलेपनं सर्वासर्यमयं देवम् अनन्दं विश्वतोमुखम् दिविसूर्य सहस्रस्य भवद्युग भवतुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तम् अनेकदा अभस्यत् देवदेवस्य शरीरे पाण्डवस्तदा तदस्स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवदस्तव देवदेहे स्वांस्तदा उदविषेक्षङ्गान् ब्रह्माणं ईशं कमलास तं रुचश्च सर्वानुरगांश्च दिव्यान् अनेकबाहुधर वक्त्रेत्रं पश्यामि त्वां सर्वदेव न अनन्तरूपं नान्तं न मध्यं न पुनस्त वादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रं च तेजो राशिं सर्वतो दीप्तिमन्दं पश्यामि त्वां दृष्णीचं समन्दादीप्तानलार्कगदिम् अप्रमेयं त्वम् अक्षरं परमं वेदितव्यं त्वम् अस्य विश्वस्य परनिदानं त्वम् अव्ययः सान्त्वः धर्मगोप्ता सनातनस्त्वं पुरुषो मदो ममे अनादिमध्यान्तम् अनन्तवीर्यमनन्तबाहुं सूर्यनेत्रं पश्यामि त्वां दीप्त हुदासवक्त्रं स्वतेजसा विश्वम् इदं तबन्तम् द्यावा पृथिव्यैर्हितम् अन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपम् उग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमिहि त्वां सुरासङ्गा विसन्धि केचित् पिता प्राञ्जलयो गृह्णन्ति स्वसीदित्युक्त्वा महर्षि सिद्धसङ्गाः सधुवन्ति त्वां स्तुभिः पुष्कलाभिः रुद्रादित्या वशवो ये च सात्या विश्वे अस्वितौ मरुदश्चोष्मपाश्च गन्धर्वयाक्षुर सिद्धसङ्गा विशुन्धे त्वां विस्मिताश्चैव सर्वे
रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुधरं बहुदंष्ट्रा करालं दृष्ट्वा लोका प्रव्यदिदास्तदाहम् नभस्पृशं दीप्तम् अनेकवर्णं व्याताननं दीप्त विशालनेत्रं दृष्ट्वा हि त्वां प्रव्यदितान्दर आत्मा धृतिं न विन्दामि समं च विष्णु तंष्ट्राकरालानि ते मुखानि दृष्ट्वैव कालानलसन्दीपानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी च त्वां दृष्टस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणो सुतपुत्रस्तदा सौ सहास्मदीयैरभिसोदमुख्यैः वक्त्राणि ते त्वरनपाना विसन्दितं श्राकरालानि भयानकानि केचित् विलग्ना दशन्नान्तरेषु सन्दृश्यन्ते कूर्णिदैरुत्तमाङ्गैः यथा नदीनां बहवो अम्बुवेगाः समुद्रं येवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीर विशन्ति वक्त्राण्यभिविश्वलन्ति यदा प्रदीप्तं ज्वलनं बदाङ्ग विशन्ति नाशया संवृतवेगाः तथैव नाशाय विशन्ति लोकास्तवाभिवक्त्राणि संवृतवेगः लेहिक्यसे ग्रसमान समन्दा लोकान् समग्रान् वद नैज्वलद्भिः तेजोभिरपूर्य जगत्समग्रं पासस्तो तवोग्रा प्रदबन्धि विष्णु आख्याहि मे को भवानुग्ररूपो नमस्तु ते देववर प्रसीद विज्ञातिं इच्छादि भवतु आत्यं न हि प्रजानामि तव प्रवृत्तिम् श्री भगवानुवाच कालोऽस्मि लोककृत प्रवृत्तो लोकान् समाहर्तुमिह प्रवृत्तः ऋते भित्वां नवपविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योधाः तस्मात् त्वम् उत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं संवृतं मयैवैते निहिता पूर्वम् एव निमित्तमार्तं भवस्वय साचिन् द्रोणं च भीष्मं च जगत्रदं च कर्णं तथान्यानपि योधवीरान् मया हतां स्वं हकीमाव्यदिष्टा यत्यस्वतेज जेता शिरणे सबत्नान् एद् संजय उवाच एतत् श्रुत्वा वचनं केवस्य कृतञ्जलिर्वेपमान क्रीटी नमस्कृत्वा भूय एवाह कृष्णं जगद्गदं भीद प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रीकीर्त्या जगद्ब्रह्मित्यनुरज्यते च रसांसि पीडानि दिशो द्रवन्ति सर्वे तमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन नमरेन् महात्मन् करीष्य ब्रह्मणोऽप्यादि च कर्त्रे अनन्द देवेश जगन्निवास त्वमक्षं असत् तत्परं यत् त्वमादिदेव पुरुषः पुराणास्त्वम् अस्य विश्वस्य परं निधानम्
वेदासि वेद्यं च परं च ताम त्वया तं विश्वम् अनन्तरूप वायुर्यमो अग्निर्वरुणः शशाङ्क प्रजापतिस्त्वं प्रभिदामहश्च नमो नमोऽस्तु सहस्रकृत्व पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् तदपृष्ठतस्ते नमोऽस्तु ते सर्वद एव सर्व अनन्दवीर्यामिद विक्रमस्त्वं सर्वं स्माप्स्योऽसि दशोऽसि सर्वः सगेदि मत्वा प्रसवं यत्उक्तं हे कृष्ण हे यादव हे सखेति अजानदा महिमानं तवेदं मया प्रमाद प्रणयेन वापि यच्चावहासर्तम् असत्कृतोषि विहारसप्यासन भोजनेषु येगो अदाप्यच्युदत्तत् समक्षं तच्चामये त्वामहम् अप्रमेयम् पिदासि लोकस्य चराचरस्य त्वमस्य भुजस्य गुरुर्करीयान् न त्वत्समोत्य यदिह कुतो अन्यो लोहत्रेय अप्यप्रतिम प्रभाव तस्मात् प्रणन्य प्रणिधाय कायं प्रसादये त्वाम् अहम् ईशम् ईट्यं पिदेव पुत्रस्य सवेग सख्युः प्रियप्रियार्या हसितेव सोढुम् अदृष्टपूर्वं ऋषितो अस्मि दृष्ट्वा भयने च प्रव्यथितं मनो मे तत्येव मे दर्शय देव रूपं प्रसीद देवेश जगन्निवास किरीटिनं कदिनं चक्र हस्तम् इच्छामि त्वां द्रष्टुम् अहं तदैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तव सुनेदं रूपं परमं दर्शितम् आत्मयोगात् तेजोमयं विश्वम् अनन्तम् आत्यं यन्मे त्वत् अन्येन तिष्ठपूर्वम् न वेदज्ञात्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपशक्य अहं लोके दृष्टुं तव अन्येन गुरुप्रवीर मा ते व्यथा मा च विबुधभावो दृष्ट्वा रूपं घोरम् ईतृममेदं व्याभेदविप्रीतमना पुनस्त्वं तत्येव मे रूपमिदं प्रभस्य संजय उवाच इत्यर्जुनं वासुदेवस्तदेतोवास्वकं रूपं दर्श्याम् आशभूयः आश्वास्यामास च पीदं येनं भूत्वा पुनः सौम्य वपुर्महात्मा दृष्टवेदं मानुषं रूपं तव सौम्यं जनार्दनः इदानीम् अस्मि संवृत्त सचेदा प्रकृतिं गतः श्रीभगवानुवाच सुदीर्दर्शम् इदं रूपं दृष्टवानसि यन्मम देवाभ्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदनैर्न तपसा नादानेन सेज्यया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वत् अन्यया शक्य अहम् एवं विदो अर्जुन ज्ञातुं दृष्टुं तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृत् मत्परमो
मत्पतः संगवर्जितः निर्वैरव सर्वभूतेषु यसा मां येदि पांडव। ओम तत्सत् इति श्रीमद् भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे विश्वरूप दर्शन योगो नाम गाधयोऽध्याय। हरे कृष्णा हरे कृष्णा हरे कृष्ण हरे राम हरे राम कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम राम कृष्ण हरे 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 राम हरे राम राम हरे हरे राम हरे राम। Chandra Murali, please unmute. ओम श्री कृष्ण परमात्मने नमः। हरि ओम। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते येषाप्यक्षरम् अव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्त उपासते शरत्यातय परयोपेतास् ते मे युक्ततमा मदग। ये तक्षरम् अन्निर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र कम् अचिन्त्यं स गूढस्तदम् असलं ध्रुवम् सन्नियम्येन्द्रियक्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मां येव सर्वभूतहिते रतः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्तहि कद्दुःखं देहवद्भिर्प्रपाप्यते। ये तु सर्वाणि कर्माणि मया संशयमत्यपरः अनन्येनैव योगेन मां त्यात्यन्त उपासते देशामहं समुत्तर्त मृत्यु संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आदस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अद उद्भवं न संशयः अद सिद्धं समातातुं न शक्नोषि मयिस्तरम् अभ्यासयोगेन ततो मा इच्छाब्दुं धनञ्जयः अभ्यासमत्तोऽसि मत्कर्म परमो भवः मत्तम् कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अदैतत्तप्योक्ष्यतोऽसि कर्तुं मद्योगम् आश्रितः सर्वकर्म फलत्यागं तद गुरु यदत्वं तमवान् श्रेया हि ज्ञानम् अभ्याजस् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्म फलत्यागासे त्यागात् शान्तिरनन्तरम् अत्तेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखशुमिः सन्तुष्टः सन्ततं योगी यदात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तसमे प्रियः यस्मान्नोद्विजते लोको लोकान्नोद्विजतेश्चयः हर्षामर्षयोद्वेगैर्मुक्तो यस्य सममे प्रियः अनभेशशिशिर्दक्षु उदासीनो गद्व्यगत सर्वरां परिज्ञात्यो
भक्तः समे प्रियः यो न हृष्यति न द्वेष्टि न शोष्यति न काङ्क्षति शुभाशुभप्रित्यागी भक्तिमान् यः समे प्रियः शमशत्रौ समित्रे स तथा मानोपमानो योः शीतोषणसिगदुकेशि केशी शमशङ्गविवच्छिदः तुल्यनिन्दास्तुतिरमौर्णी सन्तुष्टो येन केनचित्तु अनिकेतगस्त्रमतिर्भक्तिमान् मे प्रियो नरः येदु धर्मामृतम् इदं यदोत्कृतं पर्युपासते श्रद्धदानमत्परमा भक्तास्तेतीममेव प्रियः तच्छद् इति श्रीमद् भगवद्गीता सुबनिषत्तं ब्रह्म विद्यायां ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नाम 12ोऽध्यायः। हरे कृष्ण हरे राम कृष्ण कृष्ण हरे हरे राम हरे राम हरे राम हरे कृष्ण हरे हरे कृष्ण हरे कृष्ण राम हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम हरे राम हरे कृष्णा। श्रीमद् भगवद्गीता त्रयोदशोऽध्यायः क्षेत्र क्षेत्रज्ञ विभागयोगः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखं दुःखं संघातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्भित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरभिरश्वङ्ग पुत्रदारग्रहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरदुर्जनसंसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतत् ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वदोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितं
असक्तं सर्वभृत्यैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तद् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योति तमस परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं प्रोक्तोक्तं समासतः मद्भक्तये तद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यादि उदावची विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृति उच्यते पुरुष सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि पुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदस्योनिजन्मसु उपदृष्टानुमन्ता च कर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये तेवजमानन्दः श्रुत्वान्येभ्य उपासते तेऽपि चादिरन् देव्य मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञ संयोगात् तद्विद्धि भरदर्शभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्तं य पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मानात्मानं ततो याति परां गतिम् प्रकृतैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूतपृथक्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौष्मात् आकाशं नोऽपि लिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्यः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम ॐ तत्सत् हरे कृष्णा हरे हरे कृष्णा कृष्ण कृष्ण हरे हरे कृष्णा हरे कृष्णा कृष्ण राम हरे राम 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 हरे कृष्णा हरे हरे कृष्ण कृष्णा हरे राम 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 हरे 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 राम राम Yes, Shobhana Kumari. Chapter 14, please raise your hand. Chapter 14, please raise your hand. Shobhana Kumari.
Hare Krishna, chapter 14, please raise your hand, Shobhana Kumari. I think she is not there in the meeting. Yes, anyone would like to read 14th chapter? Anyone who has confidence to read can raise your hand, or you can send me message. Yes, Sumana Nayak, chant ಮಾಡ್ತೀರಾ? ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ. ಚಾಂಟ್ ಮಾಡ್ತೀರಾ? 14 ಮಾಡ್ತೀನಿ ಮಾಡ್ಲಾ? Yes, yes. ಮಾಡ್ತೀನಿ. ಅಥ ಚತುರ್ದಶೋऽಧ್ಯಾಯಃ ಗುಣತ್ರಯ ವಿಭಾಗಯೋಗಃ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಪರಂ ಭೂಯ ಪ್ರವಕ್ಷ್ಯಾಮಿ ಜ್ಞಾನಾನಾಂ ಜ್ಞಾನಮುತ್ತಮಂ ಯಜ್ಞಾತ್ವಾ ಮುನಯಃ ಸರ್ವೇ ಪರಾಂ ಸಿದ್ಧಿಮಿತೋ ಗತಾಃ. ಇದಂ ಜ್ಞಾನಮುಪಾಶ್ರಿತ್ಯ ಮಮ ಸಾಧರ್ಮ್ಯಮಾಗತಾಃ. ಸರ್ಗೇಪಿ ನೋಪಜಾಯಂತೆ ಪ್ರಲಯೇನ ವ್ಯಥಂತಿ ಚ. ಮಮ ಯೋನಿರ್ಮಹದ್ಬ್ರಹ್ಮ ತಸ್ಮಿನ್ ಗರ್ಭಂ ದದಾಮ್ಯಹಂ. ಸಂಭವ ಸರ್ವಭೂತಾನಾಂ ತಥೋ ಭವತಿ ಭಾರತ. ಸರ್ವಯೋನಿಷು ಕೌಂತೇಯ ಮೂರ್ತಯ ಸಂಭವಂತಿ ಯಾ. ತಾಸಾಂ ಬ್ರಹ್ಮ ಮಹದ್ಯೋನಿಃ ಅಹಂ ಬೀಜ ಪ್ರದಪಿತಾ. ಸತ್ವಂ ರಜಸ್ತಮ ಇತಿ ಗುಣಾ ಪ್ರಕೃತಿ ಸಂಭವಾಃ. ನಿಬಧ್ನಂತಿ ಮಹಾಬಾಹೋ ದೇಹೇ ದೇಹಿನಮವ್ಯಯಂ. ತತ್ರ ಸತ್ವಂ ನಿರ್ಮಲತ್ವಾತ್ ಪ್ರಕಾಶಕಮನಾಮಯಂ. ಸುಖಸಂಘೇನ ಬಧ್ನಾತಿ ಜ್ಞಾನಸಂಘೇನ ಚಾನಘ. ರಜೋರಾಗಾತ್ಮಕಂ ವಿದ್ಧಿ ತೃಷ್ಣಾಸಂಗಸಮುದ್ಭವಂ. ತನ್ನಿಬಧ್ನಾತಿ ಕೌಂತೇಯ ಕರ್ಮ ಸಂಗೇನ ದೇಹಿನಂ. ಹರೇ ಕೃಷ್ಣ. ಸೋಮನ ನಾಯಕ್ ಅವರೇ ಅವರು ಬಂದಿದ್ದಾರೆ. ಅವರ ಹೆಸರು ಶಿ ಹ್ಯಾಸ್ ನೇಮ್ ಶಿ ಹ್ಯಾಸ್ ಪುಟ್ ಆಸ್ ಶೋಭನಾ. ಐ ವಾಸ್ ಸರ್ಚಿಂಗ್ ಇನ್ ಶೋಭನಾ. ಸೊ SOBHN. ಎಸ್ ಶೋಭನಾ. ಓಕೆ ಓಕೆ. ಥ್ಯಾಂಕ್ ಯು. ಸಾರಿ ಸುಮನ ನಾಯಕ್. ಎಸ್ ಶೋಭನಾ, ಪ್ಲೀಸ್ ಅನ್ಮ್ಯೂಟ್ ಅಂಡ್ ಸ್ಟಾರ್ಟ್ ಚಾಂಟಿಂಗ್. ಹರೇ ಕೃಷ್ಣ. அன்மியூட் எடுக்க முடியல. Yes, unmuted. You start chanting. Unmute எடுத்தாச்சு மாம். Okay, Sumana Nayak, you continue. ಅವರು ಏನು ಅಂದ್ರೆ ಆಗ್ತಾ ಇಲ್ಲ ಅಂತ ಅವರಿಗೆ. ಕಂಟಿನ್ಯೂ ಮಾಡಿ ಸುಮನ ನಾಯಕ್. ತಮಸ್ವಜ್ಞಾಜನಂ ವಿದ್ಧಿ ಮೋಹನಂ ಸರ್ವದೇಹಿನಾಂ. ಪ್ರಮಾದಾಲಸ್ಯ ನಿದ್ರಾಭಿ ತನ್ನಿಬಧ್ನಾತಿ ಭಾರತ. ಸತ್ವಂ ಸುಖೇ ಸಂಜಯತಿ ರಜ ಕರ್ಮಣಿ ಭಾರತ. ಜ್ಞಾನಮಾವೃತ್ಯ ತು ತಮಃ ಪ್ರಮಾದೇ ಸಂಜಯತ್ಯುತ. ರಜಸ್ತಮಶ್ಚಾಭಿಭೂಯ ಸತ್ವಂ ಭವತಿ ಭಾರತ. ರಜಸತ್ವಂ ತಮಶ್ಚೈವ ಮಮ ಸತ್ವಂ ರಜಸ್ತದಾ. ಸರ್ವದ್ವಾರೇಷು ದೇಹೇಸ್ಮಿನ್ ಪ್ರಕಾಶ ಉಪಜಾಯತೆ. ಜ್ಞಾನಂ ಯದಾ ತದಾ ವಿದ್ಯಾತ್ ವಿವೃದ್ಧಂ ಸತ್ಯಮಿತ್ಯುತ. ಲೋಭ ಪ್ರವೃತ್ತಿರಾರಂಭ ಕರ್ಮಣಾಮಶಮಸ್ಪೃಹಾ. ರಜಸ್ಯೇತಾನಿ ಜಾಯಂತೆ ವಿವೃದ್ಧೇ ಭರತರ್ಷಭ. ಅಪ್ರಕಾಶೋ ಅಪ್ರವೃತ್ತಿಶ್ಚ ಪ್ರಮಾದೋ ಮೋಹ ಏವ ಚ. ತಮಸ್ಯೇತಾನಿ ಜಾಯಂತೆ ವಿವೃದ್ಧೇ ಕುರು ನಂದನ. ಯದಾ ಸತ್ವೇ ಪ್ರವೃದ್ಧೇ ತು ಪ್ರಲಯಂ ಯಾತಿ ದೇಹಭೃತ್. ತದೋತ್ತಮ ವಿದಾಂ ಲೋಕಾನ್ ಅಮಲಾನ್ ಪ್ರತಿಪದ್ಯತೆ. ರಜಸಿ ಪ್ರಲಯಂ ಗತ್ವಾ ಕರ್ಮ ಸಂಗಿಷು ಜಾಯತೆ. ತಥಾ ಪ್ರಲೀನಸ್ತಮಸಿ ಮೂಢಯೋನಿಷು ಜಾಯತೆ. ಕರ್ಮಣ ಸುಕೃತಸ್ಯಾಹುಃ ಸಾತ್ವಿಕಂ ನಿರ್ಮಲಂ ಫಲಂ. ರಜಸ್ತಸ್ತು ಫಲಂ ದುಃಖಂ ಅಜ್ಞಾನಂ ತಮಸಃ ಫಲಂ. ಸತ್ವಾತ್ ಸಂಜಾಯತೆ ಜ್ಞಾನಂ
रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखै विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गै त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचार कथं चैतान् त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःख सुखस्वस्थः समलोष्टाश्मकाञ्चन तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयो तुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते माञ्चयो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्वाव्ययस्य च शाश्वतस्य च धर्मस्य सुखसैकान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे राम हरे कृष्ण राम राम हरे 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 कृष्ण हरे राम राम हरे राम हरे राम। Yes, Jayanti Shanai, please unmute. Yes, नमस्ते माताजी। नमस्ते। ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः पुरुषोत्तमयोगः। श्री भगवान् उवाच ऊर्ध्वमूलमथ शाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अतश्चोर्ध्वप्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवादा अतश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्य स्नेह ततोपलभ्यते नातो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूया तमेव चाद्यं पुरुष प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा आध्यात्मनित्या विनिवृत्तकामा द्वन्द्वविमुक्ता सुखदुःखसंज्ञै गच्छत्यमूढा पदमव्ययं तत् न तद्भासते सूर्यो न शशङ्कानो पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम मवैवांशो जीवलोके जीवभूत सनातनः मनुष्यष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीर यदवाप्नोति यच्चाप्नो कृतामतीश्वरः गृहीत्वान्तानि संयाति वायुर्गन्धानि वाशयात् श्रोतचक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं
विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्चान्त्यात्मज्ञवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यं गतं तेजो जगद्भासमतेऽखिलम् यच्चन्द्रमसि यच्चाग्नो तत्तेजो विधि मामकम् गामि विश्य च भूतानि धारयाम्यहमोजसः पुष्टानि चौषधी सर्वः सोमो भूत्वा रसात्मकः अहं स वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तं पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सम्मिष्टो मत्तं श्रुतिज्ञानमपोहनञ्च वेदश्च सर्वैरहमेव वेद्यो वेदान्तकृत् विधेव चाहं द्वाविमौ पौरुषौ लोकेक्षराक्षर एव च क्षर सर्वाणि भूतानि कूटक्षर उवच उत्तमपुरुषस्तन्य परमात्युदाकृतः यो लोकत्रयमाविश्य बिभत्य ईश्वरः यस्मात् क्षरमति अक्षरादपि चोत्तमा अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तम यो मे माम सम्मूढो जानाति पुरुषोत्तम स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमः शास्त्रमिदमुक्तं मया नघ एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम तत्सदि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे हरे राम हरे राम हरे हरे राम हरे राम हरे राम हरे राम हरे कृष्ण Yes, chapter 16. Yes, Reena, please unmute and start. हरे कृष्ण माताजी। Hare Krishna. ओम श्री कृष्ण परब्रह्मणे नमः। अथ षोडशोऽध्यायः दैवासुर संपद विभाग योगः। श्री भगवानुवाच अभयं सत्त्व संशुद्धिः ज्ञान योग व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुत्वं मार्दवं हीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद विमोक्षाय निबन्धाय असुरीमथा मा शुचः सम्पदं दैवीम् अभिजातो असि पाण्डव द्वौ भूत सर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि च आचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्पर सम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानो अल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो अहिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा असद्ग्राहान् प्रवर्तन्ते अशुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तमुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः
आशापाशशतैर्बद्धाः कामक्रोधपरायणाः इहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्से मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरो अहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कः अन्य अस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरके अशुचौ आत्मसम्भाविताः स्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते डम्बेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरं परदेहेषु प्रदिश्वन्तो अभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रम अशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यदमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतर्विमुक्तः कौन्तेय तमो द्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिं यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ओम तत्स इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपद्विभागयोगो नाम षोडशोऽध्यायः। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। Hare Krishna, chapter 18. Who is ready? Shweta Alien Mataji? 18 chapter Mataji. Oh, 18. Sir. Okay, sorry. So, chapter 17. Who is ready? Chapter 17. I cannot see your name. Please raise your hand. Chapter 17. Anybody else would like to recite? Please message me. Okay. Sudha Mataji, please raise your hand. Sudha Mataji, can you rename your name? It will help me to find you. There are 4 Sudha. Okay. Hare Krishna Mataji. Hare Krishna Mataji. Hare Krishna. Om Tatsya Srimad Bhagavad Gita, Saptamo 17th chapter. Arjuna Uvacha Ye Shastra Vidimusritya Jajante Shraddhayanvitaha Tesham Nishta Tuka Krishna Sattvam Ahura Jastamaha Shri Bhagavan Uvacha
त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानारूप सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यच्चत्रा स एव सः यजन्ते सात्विका देवान् यक्षराक्षांसि राजसाः प्रेतां भूतगणांश्चान्ये यजन्ते तामसा जनाः अशस्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागाबलान्विताः कार्यशयन्त शरीरस्थं भूतग्रामम् अचेतसः मां चैवन्ता शरीरस्थं तान् विदेयाशुरा निश्चयान् आहारस्त्वापि सर्वस्य त्रिविधो भवति प्रियाः यज्ञस्तपस्तथा दानं तेषां वेदम् इमां शृणु आयुसत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारा सात्विका प्रियाः कट्वं लवन्ति उष्ण तीक्ष्णरूक्षा विदाहिनाः आहारा राजसस्येष्टा दुःखशोकमयप्रदाः यथा यामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टम् अपि चामेध्यं भोजनं तामसप्रियम् अफलकाङ्क्षिभिर्यज्ञो विद्धिदिष्टो य इच्यते यस्तव्यम् एवेति मनः समधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थम् अपि चैव यत् इच्छते भरतर्श्रेष्ठा तं यज्ञं विद्धि राजसं विद्धिहीनम् अष्टतानं मन्त्रहीनम् अदक्षिणं श्रद्धा विराहितं यज्ञं तामसं परिचक्षते देवद्विज गुरुप्रज्ञा पूजानं शौचम् आर्जवं ब्रह्मचर्यम् अहिंसा च शारीरं तप उच्यते अनुद्वेगाकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यासनं चैव वाङ्मयं तप उच्यते मनःप्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भवसंशुद्धिरित्येतत् तपोमानसम् उच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरै अपलकाङ्क्षिभिर्युक्तै सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोडम्बेन चैव यत् क्रियते तत् इह प्रोक्तं राजसं चलम् आद्रुवं मूढग्राहेण नात्मनो यत् पीडया क्रियते तपः पर्यशोत्स्यादनर्थं वा तत्तामसम् उदारतं दातव्यम् इति यद्दानं दीयते नूपकारिणि देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलम् उत्सिज्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञितं तत्तामसम् उदारतम् ॐ तत्सत् इति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणस्तेन वेदश्च यज्ञश्च विहितः पुरः तस्मात् ॐ इत्य उदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यानि विसन्धाय फलं यज्ञतपक्रियाः दानक्रियश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्चब्धा पार्थयुज्यते यज्ञे तपसि दाने च स्थिति सदि इति उच्योच्यते कर्म चैव तदर्थीयं सदित्येवा विधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असत् इत्युच्यते पार्थ न च तत् प्रेत्य नो हि ॐ तस्य विते श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां
योगशास्त्रे श्रीकृष्ण अर्जुन संवादे. The screen is not gone ahead, Mataji. Shri Krishna Arjuna Samvade ब्रह्म विद्यायां योग शास्त्रे श्री कृष्ण अर्जुन संवादे श्रद्धा त्रया विभाग योगो नाम सप्तदशो. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम कृष्ण कृष्ण हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम हरे राम हरे राम हरे. हरे हरे. हरे कृष्णा कृष्ण राम राम हरे हरे. हरे कृष्णा अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः. अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन. श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः. त्याजं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याजमिति चापरे. ನಿಶ್ಚಯಂ ಅವರ ಕೈಲಿ ಮ್ಯಾನೇಜ್ ಮಾಡಿಸಿ ಓದೋದಕ್ಕೆ ಹೇಮಲತಾ ಇರ್ಲಿಲ್ಲ ಅಂದ್ರೆ ಆಮೇಲೆ ಚಾಪ್ಟರ್ 18 ಕೂಡ ಆಯ್ತಾ ನೋಡಿ ಯಾರ್ಯಾರು ಓದ್ತಾರ ಅಂತೇಳಿ ಅವ್ರ ಕೈಲಿ ಮ್ಯಾನೇಜ್. निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याजं कार्यमेव तत् यज्ञो दानतपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानिति मे पार्थ निश्चितं मतमुत्तमम्. नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः. दुःखमित्येव यत्कर्म कार्यक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्. कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन संगं त्यक्त्वा फलं चैव स त्याग सात्विको मतः. न द्वेष्य कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी चिन्न संशयः. न हि देहभृता शक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते. अनिष्टं मिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्. पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्. अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पंचमम्. शरीरवाग्मनोभिर्यात् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः. तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्य कृतबुद्धित्वान् न स पश्यति दुर्मतिः. यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते. ज्ञानं ज्ञेयपरिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः. ज्ञानं कर्म च कर्ता च तिदैव गुणभेदतः
प्रोच्यते गुणसंख्याने यतावत् शृणुत्यान्यपि सर्वभूतेषु येनैकं भावम् अव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विदान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृष्णवदेकस्मिन् कार्ये सक्तमहैतुकं यत्तत्त्वार्थवदल्पं च तत्तत्तामसमुदाहृतं नियन्तं संगरहितम् अराहत्वेषः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु काम्येप्सुना कर्म साहंकारेण वा पुनः कार्ये क्रियते बहुलायासं तद्दा राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते। Hare Krishna. Danya Mataji, please unmute. Hare Krishna, Hare Krishna, Hare Krishna. Please Am start. I audible? Yes, Mataji, you are audible. Okay. Please start. Hare Krishna. मुक्त संगोनहं वादी धृत्युत्साहसमन्वितः सिद्ध्य सिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फलप्रेप्सु लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजस परिकीर्तितः अयुक्त प्राकृतस्तब्धः शठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेश्चैव गुणधस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जयां प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्ध्यार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्थान् विपरीतांश्च बुद्धि सा पार्थ तामसी धृत्या यया धारयते मनःप्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृति सा पार्थ सात्विकी यतो धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृति सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद् रमते यत्र दुःखान्तं न निगच्छति दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम् विषयेन्द्रिय संयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिर्जैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्य पलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यतः सिद्धिं रपते नरः स्वकर्म निरतसिद्धिं यथा विन्दति तच्छृणु यत प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः
श्रेयान् स्वधर्मोऽभिगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धि सर्वत्र जितात्माभिगतस्पृहः नैष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्त तृतीयात्मानं नियम्य च शब्दादीन् विषयां त्यक्त्वा रागद्वेषोऽभ्युदस्य च विविक्तवासी लघ्वाशी यत् वाक्काय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्त ब्रह्मभूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति तम सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान्यश्चास्मि तत्पदः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादात्वाप्नोति शाश्वतं पदमव्ययम् चेदसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्त सततं भव मच्चित्त सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत् त्वमहङ्कारात् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे नित्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्ता मद्याजी मां नमस्कुरु मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यप्रियतरो भुवि अध्येष्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धवाननसूयश्च शृणुयादपि यो नरः सोऽतपि मुक्तशुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेतत् श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय अर्जुन उवाच मोहस्मृतिर्लब्धा त्वत्प्रसादात् मयाच्युता स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम श्रौषम् अद्भुतं व्योमहर्षणम् व्यासप्रसादात् श्रुतवान् एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतस्त्वयं राजन् संस्मृत्य संवादमिममद्भुतं केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूधर्ध्रुवानीतिर्मधर्ममाम् ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम 18 हरे कृष्ण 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 हरे हरे राम राम हरे हरे Hare Krishna everybody. So will everybody will chant together 3 times? We will chant
Yatra Yogeshwaro Krishno पार्थो विजयो योगेश्वरो कृष्ण योगेश्वर Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Rama Hare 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 Krishna Hare Rama Hare Rama Rama Hare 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 Krishna Hare Rama Hare Rama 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 Hare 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 Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Ram, Hare Ram, Ram Ram, Hare Hare. Hare Rama Hare Rama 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 Hare Hare Ram Hare Ram, Ram Ram Hare Hare. Rama Hare Rama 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 Hare Hare Krishna Hare Krishna Krishna Hare Hare Rama Hare Rama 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 Hare Hare Rama Hare Rama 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 Hare Hare Thank you very much. Bhagavad Gita. Krishna says in Bhagavad Gita that anybody who is trying to understand this message of Bhagavad Gita, he will go back to Vaikuntha. And this is such an auspicious message. So you are taken benefit. I am extremely happy. 3 hours to do this. You are all wonderful devotees. And only we have made a platform. All devotees that come together. And like this, we can develop so many things we can develop like this. We will try so that more opportunities to come together. We do discuss Gita, and the course is also going on. We are trying to organize the course very nicely so that can give good opportunity for serious people to learn more. And you're also joining us in different ways as teachers, as admins, as volunteers. Be part of this. And you also know that we are making a beautiful temple. One good news is that on Balaram Jayanti next month, 21st, we will have the Bhumi Puja. So all of you keep in mind, if you can come to Mangalore, come, but I don't know, maybe third wave starts by that time, but we have to start our temple work. We are going ahead. We have waited enough. So Janmashtami will be very grand and beautiful. So that is also there. And if you feel like some of you already are participating, those who feel not done, please, whatever small thing. My desire is Madhukari. Little. I don't want to trouble anybody because in Corona time we are little, small. And it's a happy occasion. This has been, I think, in history of ISKCON never happened. We are not gone to rich people. Generally how temple is made. Go to rich people, you have to do aarti of them. You're very nice, you're wonderful, please help us. That's how. This temple, we didn't do anything of that sort. I didn't believe in that. I was teaching in colleges for 20 years. Krishna said, stop all this. Now you teach to public. And I started by force of Krishna. And it's going very nicely. And I'm extremely happy. Okay, so please do plan this, keep in your mind. And those who have not, many of you have already done seva. I'm extremely grateful to you. But some people though feel that they can do something. I'll give you the link. Yeah, because now we have to see that we are ready for the whole project. Small thing you can do, just small. I'm really grateful for little help, whatever you can do. Links are there for you. You can take care. And somebody feels that no, we contact you, then you leave your number here. I'll contact you. I'll send you the detail personally. Okay. Okay, so everybody enjoy. And now you should study Gita very thoroughly, very seriously. Okay, I'll design more and more better courses. I've stopped taking level 1 classes. I'm spending time with the people in level 2, level 3, level 4 classes. So we are trying to organize better and better. Don't worry if you join this batch. Every month we will have new batch starting of level 2, level 3, every month. So, okay, I missed some reason, something doesn't matter. And next month we'll make it. Okay, you can always contact her. See, when you Google Pay, when you go to Razorpay only, it will give you you go for UPI payment, it will give you Google Play. Okay? It's already there, Mataji. Karunakar Pari Mataji. You go for any one of the link. When you're going for the payment time, we just say UPI. When you go to UPI, it will show you one of the options is Google Pay. Okay? Okay. So,
if you remember, I can show you my temple thing. This is the Krishna's grace. This is the place Krishna has given us. This is our Radha Govinda ji. We are worshipping now since 2006, 15 years already. Very beautiful deities, very merciful. I wanted all of you to come take their blessings. And this is the beautiful land. And when I saw it, I could not believe. See, there is a forest all around, and the city is this side. So just in the edge of the city and this thing, no sound there, pin drop silence, which I want. Because I want my temple to be an educational place where you all can come stay for 1 month, 15 days and learn something. Not just come for 1 day. Hota na, matha teka niklo, wo business nahi karne ka tha. Generally hota hai, kahin gaye, put your head down and go. No, I want this to be a learning place. And Mangalore whole district has education. From Manipal itself, there are some a few lakh people from all over India. They come and study, a few lakh, maybe 1 million people. There are some hundreds of colleges in this district. Second thing good about this place, this is a holy place. There is Udupi, there is Dharmasala, there is Kulur Mokambika, there is Kokka Subramania. There are so many temples. People, it's a religious place. A lot of people come for temple visits there. We are combining now education and temple together. That is our center. Religious education. This will be the first place, and I think it will be very nice that all of you can participate. Okay, na? Hare Krishna. Hare Krishna, Hare Krishna, Krishna Krishna. Your Shobha Mataji's connection has gone off. Anybody likes to say something? Yes, Supriya Mataji, Hare Krishna. Hare Krishna, Prabhuji. Yes, you are in charge instead of Shobha Mataji. Yes, Prabhuji. Actually, I took in charge later. I was kicked out because of international problem. Yeah, no problem. That happens. Chalo, it's a big yagna over. Very nice. And now every word of Gita you have to study very properly and become a scholar. All of you become teachers. I want 1,000 teachers in 1 year time. Next Janmashtami, we should have 1,000 teachers with us. We will teach vigorously. Not only we can teach, what is the point in one teacher having 1,000 people? We should have a small classroom. We can personally interact with everybody. So we need help. Okay. And also now this batch is done. We have to work on next batch, all of us. See that next batch, the registration is to work hard. Okay. If you know any newspaper, anything, please let me know. I will talk to them. If you know any reporter, I'll give the material. They can make a nice article. Any magazine, you know, if you know anybody, please write to me personally. I'm giving my mail ID. Any way you feel you can help me. 2 projects are learning parallelly for me. One thing is this temple, and you all help me. I can make a beautiful temple. Second thing is this course. Either way you feel that some way you can participate. This is my email ID. Just write to me. Okay? You are an architect, you are an engineer, you are a builder, anything you are, please. I will need to have some advice what to do. And you are in software, kindly come. Okay. ठीक है. Hare Krishna. Okay. We will again have everybody's voice hearing. Hare Krishna, everybody. Hare Krishna, Prabhu. Prabhuji. Hare Krishna. Hare Krishna, Prabhuji. Hare Krishna. Hare Krishna. Krishna Hare Hare. Hare Krishna, Prabhu.